सुप्रभातम्। अद्य पुरुषसूक्तेन प्रारम्भं क्रियते। ओम श्रीगुरुभ्यो नमः। हरिः ओम। ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिज्ञो सर्वतः स्मृत्वाद्यातिष्ठद्दशाङ्गुलम् पुरुष एवेदज्ञो सर्वं यद्भूतं यच्च भाव्यम् उदामृतत्वस्येषा नो यदन्नेनातिरोहाति एतावानस्य महिमातो ध्यायाकुश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदयेत्पुरुषः पादोऽस्येहाभावत् पुनः ततो विश्वं व्यक्रामत्साशनानशने अभि ततो विराडाजायत विराजो अधिपुरुषः सजातो अत्यारिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वहुतः सम्भूतं पृषदाज्यं पशुगस्तागश्चक्रे वायव्यानारण्याग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतरुचः सामानि जज्ञिरे छन्दाकोशजज्ञिरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचो भयादातः गावो हजज्ञिरे तस्माज्जाता अजावयाः तैयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा आयजन्त साध्यारिषायश्च ये यत्पुरुषं यदाधुः कतिधा व्याकल्पयन् मुखं किमस्यासीत् किं बाहू किमूरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैस्य पद्भ्याग्नो शूद्रो अजायत चन्द्रमा मनासो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षशीर्ष्णोद्यौः समावर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकान् आकल्पयन् यत्पुरुषेण हविषा देवा यज्ञमतन्वताम् वसन्तो अस्यासीदाज्यं ग्रीष्म इत्मः शरद्धविः सप्तास्यासन् परिधयस्त्रिसप्तसविधः कृताः देवायज्ञं तन्वाना अबध्नं पुरुषं पशुं यज्ञेन यज्ञमायजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते अनाकं महिमानः सदन्त यत्र पूर्वे साध्याः सन्ति देवाः। नमो नमः। यदि यही वीडियो भी अच्छा लगता है तो लाइक कमेंट और सब्सक्राइब करें।